हस्ति स्थूलतनुः सचाङ्कुशवशः किं हस्तिमात्रोऽङ्कुशो। दीपे प्रज्वलति प्रणश्यति तमः किं दीपमात्रं तमः। वज्रेणापि हताः पतन्ति गिरयः किं वज्रमात्रं नगास्। तेजो यस्य विराजते स बलवान् स्थूलेषु कः प्रत्ययः। संस्कृतप्रदीपं प्रज्वालयन्तः प्रदीपमात्रमेव प्रसारयन्तः प्रकाशपुञ्जरञ्जकाः अयि वार्तावली प्रशंसकाः भवद्भ्यः सन्तु मदीयाः प्रणामाः। अयि संचार क्रांति योगिनाः यथा समयं सस्मयं च संस्कृति संप्रसारकाः वार्तावली समीक्षकाः मदीयामपि प्रणतिम् अभिस्वीकुर्वन्तु भवन्तः। नारायण दत्त, मन्ये सकले अपि संसारे प्रकाश प्रसारकाः एव भवन्ति वस्तुतः शक्तिमन्तः। सत्यं लते, प्रकर्षेण कृतः भवति प्रकाशः अथ प्रकाशस्य इव क्रियते प्रसारः प्रसारणं वा। प्रसारण शब्दः तु प्रसार दिवसमात्रं स्मारयति माम्। स्मृतमपि भवत्या बहुशोभनं। साम्प्रतं दर्शकान् अपि प्रसारणविषये प्रबोधयितुं प्रसारणदिवसविशेषः एव आधृतः अस्ति अस्माभिः विशेषाङ्कत्वेन वार्तावल्यै। सत्यम्। आदौ एतस्मिन् अङ्के तावत् मङ्गलसूचकं सुभाषितं प्रस्तुमः। मनसा चिन्तितं कार्यम् वाचा नैव प्रकाशयेत् मन्त्रेण रक्षयेत् गूढम् कार्ये चापि नियोजयेत्। मन में सोचे हुए कार्य को किसी के सामने प्रकट न करें, बल्कि मनन पूर्वक उसकी सुरक्षा करते हुए उसे कार्य में परिणत कर दे। Do not reveal what you have thought upon doing, but by wise counsel keep it secret, being determined to carry it into execution. वीक्षकः, भाषा भवेत् ज्ञानं वा संस्कृते भवेत् वार्ता वा सर्वविधं ज्ञानं संसारे सञ्चारमाध्यमैः एव आधिक्येन सञ्चरति। आम्, सञ्चारमाध्यमानां महत्तां निध्याय एव लोकतन्त्रस्य चतुर्षु स्तम्भेषु सञ्चारमाध्यमस्य अनन्यतां ननु गीयते एव। सर्वथा सत्यं। दर्शकाः स्मरन्तेव भवन्तः यत् सञ्चारविशेषेण एव सङ्कलितः अस्ति अस्माकम् अग्रिमः प्रवाहिवार्ता प्रभागः अपि। तावत् पश्यामः एनं प्रभागं यथाक्रमम् अधुना। प्रधानमन्त्री नरेन्द्र मोदी देशस्य 44 स्थानेषु दृश्यश्रव्यतन्त्रमाध्यमेन आयोजितं वृत्यवसरमेलान्तर्गतं चितेभ्यः नवनियुक्तेभ्यः 70,000-अधिकेभ्यः कर्मिभ्यः नियुक्तिपत्राणि वितरितवान्। एतदन्तर्गतं वृत्यवसरमेलाख्यम् उपक्रमं समर्थयद्भिः केन्द्रप्रशासनस्य विभागैः सममेव राज्यप्रशासनेषु केन्द्रशासितप्रदेशेषु च नियुक्तयः भवन्ति। अत्रान्तरे कार्यक्रमं सम्बोधयन् प्रधानमन्त्री उक्तवान् यत् भारतं केवलं नववर्षेषु एव जगतः दशमार्थव्यवस्थात्वेन प्रतिष्ठितम्। द्विदिनात्मिकीं यात्रामुद्दिश्य भारतं समागतः श्रीलङ्कायाः राष्ट्रपतिः रानिल विक्रमसिंघेः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं सम्मिल्य द्विपक्षीयाः वार्ताः कृतवान्। अत्रान्तरे द्वयोः देशयोः मध्ये आर्थिकसहयोगेन सम्बद्धेषु महत्त्वपूर्णेषु 5 सन्धिपत्रेषु हस्ताक्षराणि अपि विहितानि। प्रधानमन्त्री नरेन्द्र मोदी पोर्ट ब्लेयर स्थले वीर सावरकरान्ताराष्ट्रिय विमानपत्तनस्थलस्य नवम् एकीकृतं स्थात्रभवनं दृश्यश्रव्यतन्त्रमाध्यमेन उद्घाटितवान्। भारतीय विमानपत्तन प्राधिकरणेन प्रायः 10,7 कोटि मुद्रायाः व्ययेन स्थात्रस्य निर्माणकार्यं सम्पादितमस्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः ऐषमः भूमिसम्मानं प्रदत्तवती। एतानि सम्मानानि भूम्यभिलेखानां पूर्णतः आङ्किकीकरणाय 68 जनपदाधिकारिभ्यः अथ नवसचिवेभ्यः प्रदत्तानि। भूमिसम्मानयोजना विश्वासं सहभागितां च आधृता अस्ति, या हि खलु केन्द्रराज्यसहकारिसङ्घवादस्य एकं सुष्ठु उदाहरणम् अस्ति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाह नवदिल्ल्यां प्राथमिक कृषि ऋण समिति द्वारा कॉमन सर्विस सेंटर इत्येतेन सम्बद्धानां सेवानां समारम्भम् उद्दिश्य एकां राष्ट्रिय महासंगोष्ठीम् उद्घाट्य सम्बोधितवान्। तावत् अमित शाह नवदिल्ल्यामेव CRCS सहारा रिफंड पोर्टल इत्येतस्य वेबफलकस्य शुभारम्भमपि कृतवान्।
भारतेन नवदिल्ल्यां पारम्परिकौषधीषु भारतासियान सम्मेलनं प्रायः दशकानन्तरम् आयोजितम्। सम्मेलने कम्बोडिया वियतनाम देशौ समेत्य 10 आसियान देशाः सहभागं कृतवन्तः। सम्मेलनस्य उद्देश्यं भारतासियान देशयोः मिथः स्वीय सर्वोत्तमप्रथानां विनिमयः अथ पारम्परिकाणाम् औषधीनां क्षेत्रे भविष्यसहयोगाय मार्गदर्शिकायाः निर्माणम् इति। ऋतुविज्ञान विभागेन अग्रिम 2 दिवसाभ्यां कोङ्कण मध्य महाराष्ट्र गुजरात क्षेत्रेषु अतिवृष्टेः सम्भावना प्रकटिता अस्ति। रायगढे भूस्खलनानन्तरं राष्ट्रियापत्प्रतीकारबलस्य आपत्साहाय्याभियानं प्रचलितम्। ऋतुविज्ञान विभागेन पालघराय रक्तवर्णीया सञ्चेतना अथ मुम्बई ठाणे रायगढ़ रत्नागिरि नगरेभ्यः नारङ्गवर्णीया सञ्चेतना प्रसारिता अस्ति। श्री अमरनाथ यात्रा प्रतिकूल ऋतुस्थितौ अपि सोल्लासं समायोज्यमाना अस्ति। प्रभूत संख्यायां श्रद्धालु समूहः तत्र दर्शनार्थं याति। ऐषमः अमरनाथ यात्रावधौ स्वच्छतायामपि विशेषावधानं प्रदीयमानम् अस्ति। लते जुलै मासस्य 23तमे दिनाङ्के राष्ट्रियप्रसारणदिवसः आचर्यते। अथ कः नु जानीयात् यत् संस्कृतवार्तानां प्रसारणक्रमः अपि अत्रैव अन्तर्भवति इति। सत्यं। तर्हि अग्रिमे क्रमे हि किं संस्कृतप्रसारणपरं विशिष्टं प्रदर्शयितुं यत्येता अस्माभिः। संस्कृतवार्ता प्रसारण विशिष्टं प्रसारणमाहात्म्यप्रतिवेदनमात्रं भोः। अवगतम्। दर्शकाः, साम्प्रतं प्रसारवाहिनीभ्यः संस्कृतवार्ताप्रसारणक्रमम् अवलम्ब्य प्रस्तूयते वृत्तविशेषः एषः। अधिभारतं प्रतिवर्षं जुलै मासस्य 23तमे दिनाङ्के समायोज्यते नेशनल ब्रॉडकास्टिंग डे अर्थात् राष्ट्रिय प्रसारण दिवसः। दिवसः एषः वस्तुतः आकाशवाणी द्वारा 27+1920 तात्कालिके भारते प्रथमतः जातस्य प्रसारणस्य अस्ति स्मारकः। तदा एव बम्बईनगरात् 15 निमेषावधिकः कार्यक्रमविशेषः भारते प्रसारितः। अथ इतः प्रभृति एव भारतीयजनसञ्चारक्षेत्रे नूतनयुगः आरब्धः। ततः कालान्तरे 36+1920 ऑल इंडिया रेडियो इत्यस्य किं वा आकाशवाण्याः स्वरूपं समक्षमागतम्। वस्तुतः सततं परिवर्तमाने परिदृश्ये आकाशवाणीं समेत्य यदा दूरदर्शनं 69+1920 सेप्टेम्बर् मासिकात् 15 दिनाङ्कात् समक्षमागतं, ततः प्रभृति एव प्रसारणम् इतोपि व्यापकताम् आधुनिकतां च समवाप्तवत्। राष्ट्रिय सार्वजनिक प्रसारकस्य एतस्यैव दूरदर्शनस्य परिधिः भाषाक्षेत्रेषु अपि तदा विस्तृततरः जातः यदा 94+1920 ऑगस्ट मासस्य 21 द्विप्रहरे 1:30 साप्ताहिकं संस्कृतवार्ता प्रसारणम् अपि समारब्धम्। ततः संस्कृतवार्ताप्रसारणस्य समयः परिवर्तितः सन् यथाकालं क्रमशः 5-10-15 निमेषावधिं प्राप्तवान्। संस्कृतप्रसारणस्य क्रमः तदा हि भव्यताम् आप्नोत् यदा 15+2000 जून मासिकात् 28 दिनाङ्कात् भारतस्य संस्कृतिपरिचयपुरस्सरं नवकलेवरे पुराविद्यास्वरूपोद्घाटनाय किं वा समग्रतः सङ्गीतसाहित्यसम्पोषकः साप्ताहिकः अर्धहोरावधिकः च वार्तावलीनामधेयकार्यक्रमः प्रसारितं गतः। वस्तुतः आकाशवाण्याः 74+1920 जून मासस्य 30 दिनाङ्के यत् 5 निमेषावधिकं वार्ताप्रसारणं तदेव संस्कृतप्रसारणस्य उपजीव्यतां भजते। अद्यापि प्रतिदिवसं प्रातः सायं च 5 निमेषावधिकं वार्ताप्रसारणम् अथ प्रतिसप्ताहं प्रस्तूयमाना साप्ताहिकी च संस्कृतप्रसारणेतिहासे न कथमपि न्यूनतां भजेताम्। राष्ट्रिय प्रसारण दिवसः च एषः भविष्ये संस्कृतप्रसारणेतिहासस्य इतोपि अविस्मरणीयतां साधयन् संस्कृतिमूलं संस्कृतमेव अधिकाधिकम् उज्जीवयन् राराज्येत इति सर्वदा संस्कृतप्रियाणां हि सत्यं शिवं सुन्दरम् इत्येतद्भावप्रवर्धिका स्यात् कामना।
वार्तावलीवृत्तं DD न्यूज़। वृत्तविशेषेण ज्ञातं यत् संस्कृतवार्तानां प्रसारणक्रमे संस्कृतवार्ता सम्पादकानां प्रवाचकानां च अस्ति महद्योगदानम्। सत्यम्। अयि संस्कृतसमीक्षकाः आकाशवाण्यां संस्कृतवार्तानां प्रायः प्रसारणारम्भकेषु व्यक्तित्वेषु अन्यतमा अथ दूरदर्शनवाहिन्यां वार्तावलीकार्यक्रमस्य संकल्पना कर्तृजनेषु विशिष्टा, संस्कृतार्थं निःस्वार्थभावेन समर्पितमनसा च संलग्ना वार्तावल्योः प्राक्तनी सम्पादिका प्रवाचिका च अस्ति मंगला कौठेकर वर्या। सर्वथा सत्यं। दर्शकाः, अग्रिमे साक्षात्कारक्रमे अद्य अस्माभिः सह संवादाय समुपस्थिता अस्ति संस्कृताय निजजीवनं समर्पितवती सा एव मंगला कवठेकर वर्या। दर्शकाः, आयान्तु तावत् जानीमः संस्कृतवार्तानां प्रसारणारम्भकविषयकान् महोदयायाः अनुभवान्। महोदये, सर्वप्रथमं तु वार्तावल्याः कार्यक्रमे भवत्याः हार्दिकं स्वागतम् अभिनन्दनं करोमि। नमो नमः। नमो नमः। भवतेऽपि अभिवादनमस्तु। सममेव संस्कृतवार्ताप्रसारणसंलग्नान् सकलान् अपि वार्तावलीप्रवाचकान् प्रति, वार्ताप्रवाचकान् प्रति मदीयं हार्दम् अभिनन्दनम् अभिवादनं च अस्तु। यथा वयं जानीमः, संस्कृतक्षेत्रे एव भवत्याः अध्ययनं, पुनश्च आबहोः कालात् संस्कृतप्रसारणैः सह भवती सम्बद्धा अस्ति। वस्तुतः कीदृशी आसीत् भवदीया एषा यात्रा? कृपया एतद्विषये विज्ञापयतु। वार्ताजगति, विशेषतः संस्कृतवार्ताजगति अहं चिरकालात् संलग्नास्मि, कार्यरतास्मि। वस्तुतः यदा आकाशवाण्यां संस्कृतवार्ताप्रसारणम् आरब्धं, तदा प्रसारणारम्भस्य कतिचन मासानन्तरम् अहं तत्र प्रवेशम् अधिगतवती। यदा मया सर्वप्रथमं प्रसार्यमाणं संस्कृतवार्ताप्रसारणं श्रुतमासीत्, तदा औत्सुक्यवशात्, उत्कण्ठावशात् अहम् अतितराम् आनन्दम् अनुभूतवती। प्रसारणमिदं श्रुत्वा अहो, अभूतपूर्वमिदम्, अश्रुतपूर्वं च इदम् इत्येषासीत् मदीया भावना। तदा मम मनसि विचारः जातः। अहं तावत् तदा काले स्नातकोत्तराध्ययनस्य प्रथमवर्षे अध्ययनरता आसम्। एवं सहजरूपेण मम मनसि विचारोऽयम् आविर्भूतः यत् किं नु मयापि एतत् कार्याय प्रयतनीयम्। वस्तुतः मम मते तदा मया चिन्तितं यदेतत् नास्ति किमपि कठिनं, भाषान्तरणं, प्रसारणं, प्रवाचनं चैव, तत्र किं काठिन्यं भवेत्। आरम्भे तथैव चिन्त्यते सर्वैः। इत्येतत् मनसि विचार्य मया संस्कृतवार्ताप्रसारणाय आवेदितम्। अनपेक्षितरीत्या च अहं तत्र प्रवेशप्रक्रियायां साफल्यम् अधिगतवती। एवं च प्रारब्धः मदीयः संस्कृतवार्ताप्रसारण पदन्यासः। वस्तुतः यदा अहं संस्कृतवार्ताप्रसारणाय सर्वप्रथमं कार्यालयं गतवती, तदा काचित् भीतिरासीत्, किञ्चित् औत्सुक्यमासीत्, काचित् उत्कण्ठापि आसीत् मम मनसि। परन्तु कथ्यते न, दूरतः पर्वताः रम्याः इत्येतत् किमपि तत्र मया अनुभूतं। पुनः तत्र राजकीयवार्ताः, सामाजिकवार्ताः, वैश्विकवार्ताः, ततः परं पुनः क्रीडाजगतः वार्ताः, आर्थिकक्षेत्रसम्बद्धाः वार्ताः, जलपुरादि विपत्सम्बन्धिन्यः वार्ताः इत्येतत् सर्वमपि अनुवादकार्ये समाकलितमासीत्। तत् कथं विधेयम्? तदर्थं प्रयासपूर्वकम् अस्माभिः सरलभाषायै प्रयतितम्। एतत् सम्बद्धमेव प्रष्टुम् इच्छामि। आकाशवाण्याः अथ च दूरदर्शनसमाचारस्य
यानि प्रसारणानि भवन्ति संस्कृतसम्बद्धानि तानि कथं संस्कृतसंवर्धने सहायकानि वा भवन्ति। आकाशवाणी दूरदर्शनयोः उभयत्रापि वार्ताप्रसारणं विशेषतः संस्कृतवार्ताप्रसारणं संस्कृतस्य अभिवृद्धै महत् सहायकम् इति मे मतम्। आशैशवात् बालकः शिशुः श्रवणमाध्यमेनैव भाषाम् अवजानाति विजानाति। तस्मात् श्रवणं सर्वाधिकं महत्त्वाधायि। संस्कृतवार्तानां श्रवणेन जनाः सामान्यजनाः संस्कृतभाषायाः अवगमाय अधिकाधिकम् उत्साहिताः लक्ष्यन्ते। यतोहि वार्ताप्रसारणस्य भाषा नास्ति कठिना, नास्ति जटिला। अग्रे अहं प्रष्टुमिच्छामि, संस्कृतपत्रकारितायाः प्रायः 150 ततोप्यधिकं वा वर्षाणि पूर्णानि जातानि। जनाः संस्कृतपत्रकारिताम् अधुना इच्छन्तः सन्ति, पुनः आचरन्तः अपि सन्ति। संस्कृतपत्रकारितायाः एषा या सुदीर्घा यात्रा अस्ति, तां यात्रां भवती कथं पश्यति? पत्रकारिता वस्तुतः चिरकालात् प्रवर्तते, तथापि पुरा एषा पत्रकारिता नासीत् लोकगम्या, नासीत् जनप्रचलिता। केवलं पण्डितवर्गस्य कृते उत वा विबुधवर्गस्य कृते एव संस्कृतपत्रिका सीमितस्थानं भजते स्म। परन्तु आकाशवाणीतः दूरदर्शनाच्च वार्ताप्रसारणस्य उपकल्पनानन्तरमेव इयं भाषा जनसामान्यानां कृते सुलभा अजायत। संस्कृतवार्ताप्रसारणानाम् अनुषङ्गेणैव सामान्यजनाः अपि संस्कृतश्रवणानन्दम् अध्यगच्छन्। महोदये, वार्तावल्याः संकल्पना नाम उद्भवः यस्यां समित्यां जातं, प्रायः भवती अपि तस्याः समितेः सदस्या आसीत्। कथं पश्यति भवती यदा वार्तावल्याः प्रथमस्य अङ्कस्य प्रसारणम् आसीत्, पुनश्च अधुना यदा वार्तावली प्रसारणस्य 400 अङ्काः पूर्णतां गताः, कथम् अवलोकयति एनां वार्तावलीम्? वार्तावली खलु मम कृते अतीव प्रिया प्रस्तुतिः अस्ति। यतोहि वार्तावली कार्यक्रमस्य आरम्भात् प्रभृति अहं तत्र संलग्ना आसम्। वार्तावली कार्यक्रमः तत्र अधिकारिभिः, ये हि तदानीन्तने काले दूरदर्शने कार्यरताः आसन्, ये च संस्कृतप्रेमिणः आसन्, तैः मूर्तरूपताम् आपादिता। वस्तुतः एतदर्थं तैः तत्काले येऽपि जनाः संस्कृतवार्ताप्रसारणकार्ये संलग्नाः आसन् दूरदर्शने, ते सर्वेपि समामन्त्रिताः। परस्परं विचारविनिमयो जातः। ततश्च सुविचार्य सुव्यवस्थाप्य वार्तावली संकल्पना कृतित्वम् आपादिता। वस्तुतः ये जनाः संस्कृतवार्ताप्रसारणम् अनुदिनं नैव शृण्वन्ति, तेऽपि वार्तावली विषये अतीव उत्सुकाः लक्ष्यन्ते। किमर्थं? ते हि अभिरुचिमन्तः सन्ति वार्तावल्याः गीतानुवादविषये, गीतानुवादप्रस्तुतिविषये। यतोहि सामाजिकप्रसारमाध्यमेषु इमानि अनूदितगीतानि अतीव लोकप्रियतां भजन्ते। अन्ते च राष्ट्रियप्रसारणदिवसावसरे संस्कृतदर्शकेभ्यः, विशेषरूपेण वार्तावलीदर्शकेभ्यः कः अस्ति भवदीयः सन्देशः? संस्कृतप्रसारणदृशा अयं दिवसः, भारतीयप्रसारणदिवसः अतीव महत्वाधायकः इत्यस्ति मे मतम्। यतोहि संस्कृतक्षेत्रे, संस्कृतपत्रिकारिताक्षेत्रे वार्ताप्रसारणम् अतीव महत्वपूर्णं लक्ष्यते। अधुना च सामान्यजनाः अपि गीतानुवादं श्रुत्वा उत वा संस्कृतवार्ताः श्रुत्वा संस्कृतं लेखयितुम्, अध्येतुम्, अभ्यस्तुं वा प्रयतितुकामाः लक्ष्यन्ते।
संस्कृतपत्रकारिता न केवलं संस्कृतप्रवाचनमेव अपेक्षते। प्रवाचनकार्येऽपि संस्कृतप्रसारणकार्येऽपि प्रवाचनं भवति, वार्तावृन्दस्य प्रस्तुति संयोजनं भवति, पुनः विविधक्षेत्रेभ्यः वार्ता संकलनं भवति, पुनः वार्तानां सम्पादनं भवति। तन्त्रदृष्ट्यापि ये केऽपि तान्त्रिक विधयः सन्ति तेऽपि तत्र महत्वाधायिनः सन्ति। एतत् सर्वमपि सम्प्रति संस्कृतवार्ताप्रसारणस्य अनुषङ्गेण संस्कृतपत्रकारिता क्षेत्रे युवजनैः विशेषतः प्रयतनीयम् एतदर्थम्। अयमेव संस्कृतस्य विश्वगुरुत्वेन प्रतिष्ठापनायै महत्वपूर्णः पदन्यासः सिद्ध्येत इत्यस्ति मे मतम्। भवन्तः सर्वेपि येऽपि अत्र कार्यरताः सन्ति ते तु एतदर्थं प्रयतमानाः सन्त्येव, संस्कृतस्य सेवामेव विदधन्ति। एवमेव अन्यैरपि ये संस्कृताधीयानः छात्राः सन्ति तैः अपि संस्कृतक्षेत्रे पत्रकारिता क्षेत्रे विशेषेण एतत् कृते प्रयतनीयं। संस्कृतवार्ताप्रसारणं भारतीयप्रसारणदिवसस्य अनुषङ्गेण इतोपि उच्चतरपदे प्रतिष्ठापनीयम् इत्यस्ति मम अयं सन्देशः। धन्यवादः महोदये, भवती एतस्मै संवादाय समयं कल्पितवती। एतदर्थं वार्तावलीगणपक्षतः दूरदर्शनसमाचारपक्षतः च भवत्यै हार्दिकान् धन्यवादान् विज्ञापयामि। नमो नमः। ममापि सादरं धन्यवादाः। जयतु संस्कृतं। नमो नमः। शोभनः संवादः संचारबलेन सर्वविधाचारान् समाचारान् च साधयन्तः समीक्षकाः न केवलं संचारमाध्यमैः एव सूचनाः प्रसार्यन्ते, प्रत्युत चलच्चित्रमाध्यमानामपि अत्र भवति महती भूमिका। सत्यं, कार्यक्रमम् अग्रे सारयन्तः वयम् अधुना यूट्यूब इत्यत्रत्येन वेदिका प्रकाशनेन निर्मिताम् अनुप्राणितां चलच्चित्राधृतां संस्कृतकवितां प्रस्तुमः। अशितं न अम्ब वदसि असत्यं न अम्ब मुखमुद्घाटय कृष्ण कृष्ण आमम्ब मृत्तिका भुक्ता न अम्ब वदसि असत्यं न अम्ब मुखमुद्घाटय शोभनं विविधमाध्यमैः संस्कृतप्रसारः इत्थमेव सततं वर्धेत। दर्शकाः सञ्चारविशिष्टे वार्तावल्याः अङ्के एतस्मिन् समयबद्धाः वयम् अधुना अवसानं घोषयामः। अन्ते तावत् माधवी मधुकरस्वरविभूषितं शिवस्तोत्रपरं सुमधुरसङ्गीतं प्रसारयामः।
संस्कृतसूचितां शुचितां शिवानुस्यूतां शिवतां च सदा संस्मरन्तः समर्पयामः सर्वेभ्यः सादरं सस्नेहं च नमः।